समनुस्मृततावगाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपतिष्ठः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवतर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादं स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षमत व्यधीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकान्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्यां कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्ये कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।